बृहस्पतिवार दिन का महामंत्र सुनते ही ग्रह गोचर आपके दुश्मनों को पागल बना देगा, क्योंकि सनातन धर्म में देवताओं के गुरु बृहस्पति को एक शुभ देवता और ग्रह माना जाता है। देव गुरु बृहस्पति को नवग्रहों में से एक बृहस्पति के शुभ प्रभाव से सुख, सौभाग्य, लंबी आयु, धर्म लाभ आदि मिलता है। आमतौर पर देवगुरु बृहस्पति शुभ फल ही प्रदान करते हैं, लेकिन यदि कुंडली में अगर बृहस्पति किसी पापी ग्रह के साथ बैठ जाएं, तो कभी कभी अशुभ संकेत भी देने लगते हैं। ऐसे में बृहस्पति देवता की पूजा आराधना करने और बृहस्पति मंत्र का जाप करने से उनकी कृपा मिलने लगती है और दोष दूर हो जाता है। भक्तों, आज मैं बृहस्पति देव के उस मंत्र का उच्चारण पाठ करने जा रहा हूं, जिस उच्चारण पाठ को श्रवण करके आप भी देवगुरु बृहस्पति का आशीर्वाद अतिशीघ्र प्राप्त कर सकते हैं, क्योंकि यह बहुत ही प्रभावशाली मंत्र है। भक्तों, मान्यता है कि इस मंत्र का जो भी व्यक्ति बृहस्पतिवार के दिन जाप करते हैं या उच्चारण पाठ को श्रवण करते हैं, उस व्यक्ति के कुंडली में उत्पन्न सभी प्रकार की बाधाएं स्वतः समाप्त हो जाती हैं, सभी शत्रुओं का नाश होता है और जो भी दुश्मन बेवजह परेशान करने की चेष्टा करता है, उसके कुंडली में ग्रह गोचरों के कुप्रभाव दुष्ट शत्रुओं को पागल बना देती है। भक्तों, अगर आप भी इस पाठ उच्चारण को श्रवण करके शत्रुओं से मुक्ति और सुख प्राप्त करने के इच्छुक हैं, तो मंत्र उच्चारण पाठ को सुनते समय ग्रहों के कुप्रभाव से मुक्ति पाने, शत्रुओं से छुटकारा और सुख प्राप्ति की कामना करते हुए देवगुरु बृहस्पति से निवेदन करते हुए मंत्र संख्या पर अपना ध्यान केंद्रित करके मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। देवगुरु बृहस्पति के आशीर्वाद से आपका जीवन खुशहाल होना प्रारंभ हो जाएगा। भक्तों, गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरु नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरु नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरु नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरु नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरु नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधेशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुराजः कुडममद्भुतिः लोकपूज्यो लोकगुरो नीतिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बुधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो
ग्रह पीड़ापहारकः दयाकरः सौम्य मूर्तिः सुराजः कुडममद्धुतिः लोकपूज्यो लोकगुरु निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्य मूर्तिः सुराजः कुडममद्धुतिः लोकपूज्यो लोकगुरु निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्य मूर्तिः सुराजः कुडममद्धुतिः लोकपूज्यो लोकगुरु निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः गुरुर्बोधस्पतिर्जीवः सुराचार्यो विदाम्बर वागीशोधीशनो दीर्घश्मश्रुः पीताम्बरो युवा सुधादृष्टिः ग्रहाधीशो ग्रह पीड़ापहारकः दयाकरः सौम्य मूर्तिः सुराजः कुडममद्धुतिः लोकपूज्यो लोकगुरु निर्तिज्ञो नीतिकारकः तारापतिश्च अंगिरसो वेदवैधपितामहः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें। भक्तों, धैर्य रखें और सही कर्म करें।